स्वागतं भवतां लेटेक् उपयुज्य एकं सरलं डॉक्युमेंट कथं निर्मातव्यम् इति अस्मिन् मौखिकशिक्षणे पठाम। मैक ओएस एक्स ऑपरेटिंग सिस्टम मध्ये एतां प्रक्रियां विवृणोमि। अन्यस्मिन् ऑपरेटिंग सिस्टम मध्ये अपि समान पद्धतिः उपलभ्यते, यथा लिनक्स, विंडोज इत्यादि। प्रथमं तावत् स्वस्य एडिटर उपयुज्य सोर्स फाइल इत्यस्य निर्माणं करणीयं भवता। Emacs इति मम प्रियम् एडिटर। सञ्चिकायाः hello.tex इति नामकरणं कृतं मया। लेटेक् इति सञ्चिकायाः अनुबन्धः। यद्यपि अस्य वर्णानुक्रमः TEX इति, तथापि टेक् इति उच्चार्यते। लेटेक् निमित्तम् इदम् औत्सर्गिकमस्ति। वयं कीदृश डॉक्युमेंट निर्मातुम् इच्छामः इति अस्माभिः लेटेक् प्रति निवेदनीयम्। अहं लेखस्य डॉक्युमेंट निर्मातुम् इच्छामि। इत्थम् एतत् सेव् करोतु, तन्नाम रक्षतु। तत्र बहवः अन्य प्रकाराः अपि शक्यन्ते, तेषु कतिचन वयम् अन्य अभ्यासक्रमे पठामः। अहं फॉन्ट आकारं 12 इति चिनोमि। लेटेक् मध्ये 11.10 वा इति फॉन्ट आकारौ प्रसिद्धौ स्तः। इदानीं डॉक्युमेंट आरभे। अत्र अक्षराणि उट्टङ्कयामि। हेलो वर्ल्ड इति। इदं डॉक्युमेंट समापयामि, रक्षामि च। आरम्भसमापनयोर्मध्ये यत् उट्टङ्कितं भवति तत् अन्तिमफलिते एव दृश्येत। एतदेव सोर्स फाइल इति उच्यते। अस्य hello.tex इति नामकरणं कृतं मया। पीडीएफ लेटेक् इति कमाण्ड उपयुज्य इदं सङ्कलयामि। ततः वयम् अत्र आगच्छामः। कमाण्ड दर्शयामः। पीडीएफ लेटेक् hello.tex इति। एतस्य सङ्कलनं कर्तुं टेक् इति अनुबन्धं विना अपि वयं पीडीएफ लेटेक् hello इति कमाण्ड उपयोक्तुं शक्नुमः। इत्थम् अस्यां परिस्थितौ टेक् इति डिफॉल्ट् अनुबन्धः उपयोक्तुं शक्यते। लेटेक् सोर्स फाइल इत्यस्मात् पीडीएफ फाइल निर्मातुं पीडीएफ लेटेक् इति कमाण्ड उपयुज्यते। एतद् अनन्तरं लेटेक् कतिचन विज्ञापनात्मक सूचनाः करोति। यत् एताः सूचनाः अपि hello.log इति सञ्चिकायां संगृहीताः भवन्ति, यथा वयमत्र पश्यामः। ध्यातव्यमस्ति यत् हेलो इति शब्दः अस्माभिः निर्मितासु प्रत्येकं सञ्चिकासु दृश्यते इति। इदानीं hello.pdf इति फाइल उद्घाटयामः। मम मैक सिस्टम मध्ये स्किम् hello.pdf इति कमाण्ड प्रयुज्य इदम् उद्घाटयामि। स्किम् इति निःशुल्कं पीडीएफ रीडर मैक ओएस एक्स निमित्तम् उपलभ्यते। एतत् कमाण्ड द्वारा स्किम् रीडर hello.pdf इति फाइल उद्घाटयति। यथा अपेक्षितम् अस्मिन् केवलम् एकं वाक्यम् अस्ति। अहम् एतां सञ्चिकां झूम् करोमि। स्किम् उद्घाटितस्य पीडीएफ फाइल इत्यस्य नूतनतमं संस्करणं दर्शयति। उदाहरणार्थम् अहमत्र परिवर्तनं करोमि। नाम अत्र अन्यत् हेलो वर्ल्ड इति शब्दद्वयं योजयामि। तद् रक्षामि। सङ्कलयामि च। तद् अनुमन्ये। इदानीम् इदं नूतनतमं जातम्। एतद् अधुना डिलीट करोमि। रक्षामि। सङ्कलयामि च। इदानीं तत् पूर्वस्थितिं प्राप्नोत्। ध्यातव्यमस्ति यत् सञ्चिकायाः रक्षणात् अहं सर्वदा सङ्कलनं करोमि। भवान् प्रथमं रक्षतु, अनन्तरं सङ्कलनं करोतु। यदि भवान् न रक्षति तर्हि यानि कानिचन परिवर्तनानि भवता कृतानि तेषां पूर्वरक्षणात् अनन्तरं सङ्कलितस्वरूपे समावेशः न भविष्यति। इदं मौखिकशिक्षणं निर्मातुम् एतानि त्रीणि विंडोज आयोजितानि। डॉक्युमेंट्स् इत्येषां निर्माणार्थं भवता ईदृश आयोजितस्य आवश्यकता नास्ति। तथापि भवता अन्यत् एडिटर, पीडीएफ रीडर च इत्येतयोः उपयोगः कर्तुं शक्येत यदृच्छया। लेटेक् इति उपयोक्तुं प्रत्येकं जनेन एतानि सोपानानि द्रष्टव्यानि। सोर्स फाइल इत्यस्य निर्माणं, पीडीएफ इत्यस्य सङ्कलनं, दर्शनं च।
अहं भवन्तं सोर्स फाइल इत्यस्मिन् परिवर्तनं कृत्वा इमानि सोपानानि कर्तुं प्रेरयामि। तत्र यदि भवान् इच्छति तर्हि इतोऽपि कतिचन अक्षराणि बेगिन् तथा च एण्ड डॉक्युमेंट इत्यनयोः मध्ये उपयोजयितुं शक्नोति। भवान् hello.log फाइल द्वारा अपि द्रष्टुं शक्नोति। इदानीं शिक्षणम् इदं सन्दर्शनेन सह अनुवर्ते। एतत् प्रथमं डिलीट करोमि। प्रथमं तावत् अहं लेटेक् इत्यस्य लाभान् वदामि। लेटेक् इति अत्यन्तम् उत्कृष्टं टाइपसेटिंग तन्त्रांशः नाम सॉफ्टवेयर अस्ति। लेटेक् उपयुज्य निर्मितानां डॉक्युमेंट्स् इत्येषां गुणवत्ता अद्वितीया एव। लेटेक् इति निःशुल्कम् ओपेन सोर्स च तन्त्रांशः। इदं विंडोज, यूनिक्स, मैक, लिनक्स च इति सिस्टम्स् मध्ये अपि उपलभ्यते। लेटेक् मध्ये अलभ्यानि वैशिष्ट्यानि सन्ति यथा समीकरणं, पाठाः, विभागाः, अङ्काः, कोष्टकानि इत्येषां स्वयंचलितसूचीकरणं, बहूनां गणितात्मक समीकरणानां डॉक्युमेंट्स् अपि सहजतया लेटेक् मध्ये निर्मातुं शक्यन्ते। परिवर्तनात्मक प्रारूपेण सह बिब्लियोग्राफिक एंट्रीज़ अपि सहजतया निर्मातुं शक्यानि। अत्र प्रारूपणस्य चिन्तां वहन् प्रयोक्ता इतोऽपि महत्त्वपूर्णाः कृतिः अपि कर्तुं शक्नोति लेटेक् मध्ये, यथा कल्पनानां कंटेंट जनरेशन तथा च तार्किक अनुक्रमः। लेटेक् इत्यस्य इतोऽपि बहवः मौखिक अभ्यासाः सन्ति। अधः उक्तानां मौखिकशिक्षणं प्राप्तुं मौद्गल्य.org इति अत्र सम्पर्क्यताम्। संकलनं, पत्रलेखनं, वृत्तलेखनं, गणितात्मकव्यवस्था, समीकरणानि, कोष्टकानि, अङ्काः, बिब्लियोग्राफी इत्यस्य निर्माणं, इनसाइड स्टोरीज ओफ बिब्लियोग्राफी च एषाम् अभ्यासानाम् एषः क्रमः उत्तमपरिणामार्थं प्रोक्तः। उपर्युक्त सम्पर्कसूत्रे एतद् अभ्यासक्रमं निर्मातुम् उपयुक्तानि सोर्स फाइल्स् अपि उपलभ्यन्ते। विंडोज ओएस मध्ये लेटेक् प्रतिष्ठापनं कथम् इति शिक्षणयोजनां कुर्वन्तः स्मः वयम्। भविष्यति काले अन्य शिक्षणम् अपि उपलभ्येत, यथा स्लाइड प्रेजेन्टेशन् निमित्तं बीम। इदं सन्दर्शनं लेटेक् उपयुज्य बीम इत्यस्य साहाय्येन कृतं वर्तते। सूचनाः काश्चन। यथाशक्यं बहवः मौखिकाभ्यासाः सम्पर्क्यन्ताम्। सः एव तेषाम् अध्ययनं करोतु च। एकां सक्रियां लेटेक् सञ्चिकाम् उपयुज्य आरभताम्। एकस्मिन् समये परिवर्तनम् एकं करोतु, तद् रक्षतु, सङ्कलयतु च। यत्किमपि कृतं तस्य कार्यान्वयः भवति इति अग्रिमपरिवर्तनात् पूर्वं निश्चिनोतु। सङ्कलनात् पूर्वं सोर्स फाइल इत्यस्य रक्षणं करणीयम् इति स्मरतु। लेटेक् विषयकाणि बहूनि पुस्तकानि सन्ति। वयं द्वे सूचयामः। प्रथमं पुस्तकं लेटेक् इत्यस्य निर्मात्रा लेस्ली लैम्पोर्ट् अनेन लिखितम्। एतत् पुस्तकं न्यूनमूल्येन भारतीय संस्करणे अपि उपलभ्यते। प्रगतप्रयोक्तारः लेटेक् कम्पेनियन् इति पुस्तकं द्रष्टुं शक्नुवन्ति। प्रथमं पुस्तकम् अपि च अन्तर्जाले शोधनम् इति बहुशः पर्याप्तं भवति। तथापि लेटेक् विषयक सर्वविध साहित्यार्थं ctan.org इति मुख्य सम्पर्कसूत्रमस्ति। एतत् कार्यार्थं नेशनल मिशन ऑन एजुकेशन थ्रू ICT इत्यस्मात् धनं प्राप्यते, यत् MHRD भारतसर्वकारेण आरब्धमस्ति। एतन्निमित्तं साक्षात् .ac.in इति सम्पर्कसूत्रं वर्तते। मौखिकशिक्षणमिदं मिशन इत्यस्य टॉक टू अ टीचर इति प्रकल्पस्य प्राथमिकं सोपानं, यत् CDEP IIT इत्यनेन संयुक्तमस्ति। तन्त्रांशस्य विकासप्रसिद्धिः इति शिक्षणस्य अस्य उद्देशः, तस्य उपयोगः च FOSSEE.in इत्यनेन समन्वितं भविष्यति। फ्री एंड ओपन सोर्स सॉफ्टवेयर इन साइंस एंड इंजीनियरिंग एजुकेशन इति FOSSEE इत्यस्य पूर्णं रूपम्। एषः प्रकल्पः अपि नेशनल मिशन ऑन एजुकेशन अनया संस्थया साहाय्यभूतः। इतोपि मौखिकशिक्षणार्थं तेषाम् अन्यभाषा शिक्षणार्थं च एतानि सम्पर्कसूत्राणि पश्यन्तः भवन्तु। अत्र मौखिकशिक्षणमिदं समाप्नोति। सम्पर्कार्थं धन्यवादाः। मौखिकशिक्षण प्रकल्पनिमित्तं मुम्बईतः एषा घाग्नन्दिनी आपृच्छते भवन्तं। पुनः